हरे कृष्ण। श्रीमद् भगवद गीता तृतीय अध्याय अथ कर्मयोग। जयसि चत्कर्मण ते मता बुद्धि जनार्दन तत्किम कर्मणि घोरे मम नियोजयसि केशव। व्यामिश्रेणैव वाक्येन बुद्धिर्मोहयसि भवे तत् एकं वद निश्चित्य येन श्रेय अहमप्नुयाम्। श्रीभगवानुवाच लोके अस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया अनघ ज्ञानयोगेन साङ्ख्येन कर्मयोगेन योगिनम् न कर्मणाम् अनारम्भत निष्कर्मं पुरुष अश्नुते न च सन्न्यत एव सिद्धिं समधिगच्छति न हि कश्चित् क्षणम् अपि जातु तिष्ठति अकर्मकृत् कार्यते हि अवशः कर्म सर्वः प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स्व उच्यते यत्त्वेन्द्रियाणि मनसा नियम्य आरभते अर्जुन कर्मेन्द्रियैः कर्मयोगम् आसक्तः स विशिष्यते नियत्वं कुरु कर्म त्वं कर्मजय हि अकर्मणः शरीरयात्रा अपि च तेन न प्रसिद्ध्यत् अकर्मणः ज्ञेयर्थकर्मणः अन्यत्र लोक अयं कर्मबन्धनः तत् अर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर सहायगः व्रजः सृष्ट्वा पुरा उवाच व्रजपतिः अनेन वृष्य विश्वद्वम् इष्ट अव अष्ट इष्ट कामधुक् देवान भावयत अनेन ते देवा भावयन्तव परस्परं भावयन्तः श्रेयः परम् अवाप्स्यत् इष्टन् वो गणिव देवा दर्शन्ते योगभावितः तैदत्तन् अप्रदयाय यभुङ्गतेस्तेन एव च यज्ञशिष्ट अशिनः सन्तः मुच्यन्ते सर्वक्लिन्बिषया भुञ्जन्ते ते तु अहं पापा ते पचन्ति आत्मकारणात् अन्नद् भवन्ति भूतानि पर्यत् अन्नवश असन्तव यज्ञद् भवति पर्यन्न यज्ञः कर्म समुद्भव कर्म ब्रह्म उद्भवं वृद्धि ब्रह्म अक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठिता एवं प्रवर्तितं चक्रं न अनुवर्तयति यः अघायो इन्द्रियारम्भोगं पार्थ स जीवति यतु आत्मरतिव स्यात् आत्मतृप्तः च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते न एव तस्य कृतेन अर्थः न अकृतेन इह कश्चन न च यस्य सर्वभूतेषु कश्चित् अर्थव्यपाश्रयः तस्मात् आसक्तः सततं कार्यं कर्म समाचर आसक्तः हि अचरन् कर्म परम् अपनोति पुरुषः कर्मण एव हि संसिद्धिम् अस्थितः जनकादयः लोकसङ्ग्रामः एव अपि सम्पश्यन् कर्तुम् अर्हसि यत् यत् आचरितश्रेष्ठ तत्तत् इव इतरजनः स यत् प्रमाणं कुरुते लोकत्वत्वनुवर्तते न मे पार्थ अस्ति कर्तव्यं त्रिषु लोकेषु कश्चिन् न अनवक्तम् अवक्तव्यं वर्ते एव च कर्मणि यदि अहं न वर्तेयं जातु कर्मणि ततन्द्रितः मामवर्तनुवर्तन्ते मनुष्याः पार्थ सर्वशः उत्सिदेयु इमे लोका न कुर्यं कर्म चेत् अहं शङ्करस्य च कर्तस्यम् उपनयनमिमं प्रजा शक्ताः कर्मणि अविश्वङ्गत् यथा कुर्वन्ति भारत कुर्यात् विद्यं तथा आसक्ता चिकीर्षु लोकसङ्ग्रामः न बुद्धिभेदं जनयत् अज्ञानं कर्मसङ्गिनं यश यत् सर्वकर्मणि विद्वान्युक्तः समाचरन् प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा
कर्म आत्मन इति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मविभागः गुणागुणेषु यस्यन्ते इति मत्वा न सज्जते प्रकृते गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् अकृष्णं विदुमद्यन् कृष्णविद् न विचलयेत् मयि सर्वाणि कर्माणि संन्यस्य अध्यात्मा चेतसा निराशी निर्ममं भूत्वा युज्यस्व विगतज्वरम् यमे मतम् इदं नित्यम् अनुतिष्ठन्ति मानवः श्रद्धवन्तः अन्तः श्रूयन्तः मुच्यन्ते ते तु अपि अकर्मभिः ये तु एतत् अभ्यसूयन्तः न अनुतिष्ठति मे मतं सर्वज्ञानविमूढात्तन् विधिनष्टचेतसः स्वदृशं चेष्टते स्वज्ञाः प्रकृते ज्ञानवान् अपि प्रकृतिं यान्ति भूतानि निग्रहः किम करिष्यसि इन्द्रियस्य इन्द्रियस्य अर्थे रागद्वेषौ व्यवस्थितौ तयनं वस्य न आगच्छेत् तौ हि अस्य परिपन्थिनौ श्रेयान् स्वधर्मं विगुणमनः परधर्मात् स्वनुतिष्ठत् स्वधर्मनिधनं श्रेयः परधर्मं भावः अर्जुन उवाच अथ केन प्रयुक्त अयं पापं चरति पुरुषः अनिच्छन्न अपि वाञ्छेय बलत् इव नियज्यते श्रीभगवानुवाच कामो एष क्रोधो एष रजोगुणसमुद्भवः महाशर महापापः विधि एनम् इह वै धूमेन अव्रियते वहि यथा आदर्शमलेन च यथा उल्लेन आवृत्य तथा तेन इदम् आवृतं ज्ञानम् एतेन ज्ञानानि नित्यवैरिणा कर्मरूपेण कन्तेय दुष्पूरेण अनेन इन्द्रियाणि मनोबुद्धि तस्य अधिष्ठानम् उच्यते एतैर्विमोहति एष्ट ज्ञानावृत्य देहिनां तस्मात् त्वम् इन्द्रियाणि आदौ नियम्य भरत सर्व पापानां व्रजाहि हि एनं ज्ञानविज्ञानानाशनम् इन्द्रियाणि पराणि आहुः इन्द्रियव्यपरं मनः मनस तु परा बुद्धिः बुद्धेः परततुष एवं बुद्धेय परं बुद्ध्वा संस्तभ्य आत्मनम् जयि शुक्रं महाबाहो कामरूपं दुर्शनम् इति श्रीमद्भगवद्गीता कर्मयोग नाम तृतीय अध्याय श्लोक पठन् समाप्तम् हरे कृष्ण।